दशकं 13 हिरण्याक्षवधः। हिरण्याक्षं तावत् वरदभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दन्स्तव बलं स मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ इति स मुनिना दर्शितपथः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधौ आधाय प्रसवमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटकटरवोद्घुष्टवियता रणोत्सुक्यात् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्याथ प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिन् तव खलु गदायां दिति भुवो गदा गाथाद् भूमौ झटिति पतितायाम् अहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलं कालप्रतिमऋषिदैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलव निपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिः अभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव करसरोज प्रमथितो गलद्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितः अतिः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन् अध्वरतनुं त्वयि छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ स्त्रुगपि वदने चोदर इडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशे प्लुपसदः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।